इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः पुनीतत्रिपाठी। आदौ मुख्यवार्ताः। प्रधानमन्त्रिणा नरेन्द्रमोदिना अद्य 62,000,कोटिरूप्यकाणां विविध युवा केन्द्रित उपक्रमाणाम् अनावरणं कृतम्, येन सम्पूर्णे देशे शिक्षायाः, कौशलस्य, उद्यमशीलतायाः च कृते निर्णायकप्रेरणाः प्राप्ताः। मुख्यनिर्वाचनायुक्तस्य ज्ञानेशकुमारस्य नेतृत्वे निर्वाचनायोगेन अद्य आगामिने विधानसभानिर्वाचनार्थं सज्जतामालक्ष्य राजनैतिकदलैः सह विचारविनिमयः कृतः। केन्द्रीयस्वास्थ्यमन्त्रालयेन परामृष्टं यत् द्विवर्षात् अल्पवयस्केभ्यः बालेभ्यः काशशैत्ययोः समनौषधयः नैव प्रदद्युः। जम्मूकश्मीरप्रदेशे प्रतिकूलऋतोः कारणात् श्वः आरभ्य मासस्य 7दिनाङ्कपर्यन्तं श्रीमाता वैष्णोदेव्याः यात्रा स्थगिता भविष्यति। अपि च क्रिकेट् क्रीडायाम् अद्य अहमदाबादनगरस्य नरेन्द्रमोदी क्रीडाङ्गणे प्रथमायां निकषक्रीडायां भारतीयदलेन वेस्टइण्डीज दलं 40+100 धावनाङ्कैः पराजितम्। अथ वार्ताः विस्तरेण। प्रधानमन्त्रिणा नरेन्द्रमोदिना अद्य 62,000,कोटिरूप्यकाणां विविध युवा केन्द्रित उपक्रमाणाम् अनावरणं कृतम्, येन सम्पूर्णे देशे शिक्षायाः, कौशलस्य, उद्यमशीलतायाः च कृते निर्णायकप्रेरणाः प्राप्ताः। नवदिल्ल्याः विज्ञानभवने आयोजिते कौशल दीक्षान्त समारोहे प्रधानमन्त्रिणा अद्यतनीकृत ITI PM सेतु इत्यनेन माध्यमेन प्रधानमन्त्रिणः कौशलस्य तथा वृत्त्यवसरक्षमतायाः परिवर्तनस्य आरम्भः कृतः। विविध युवा केन्द्रित उपक्रमाणाम् उद्घाटनानन्तरं जनसमूहं सम्बोधयन् प्रधानमन्त्री अवदत् यत् राष्ट्रनिर्माणस्य कृते कौशलस्य महत्वपूर्णं योगदानमस्ति। सः अवदत् यत् तस्य सर्वकारः कौशलं, नवान्वेषणं च प्रबलतया केन्द्रीकृत्य भविष्यस्य नेतृत्वाय युवशक्तिं सज्जीकरोति। आज PM सेतु योजना की शुरुआत की गई है। देश भर में हमारे 1,000 से ज्यादा ITI इंस्टीट्यूशंस को इसका फायदा होगा। PM सेतु योजना के माध्यम से इन ITIs को अपग्रेड किया जाएगा। यहाँ नई मशीनें आएगी, इंडस्ट्री के ट्रेनिंग एक्सपर्ट यहाँ आएंगे, कारुकलम भी आज की और फ्यूचर की डिमांड के हिसाब से अपग्रेड होगा। PM सेतु योजना दुनिया की स्किल डिमांड से भी भारत के युवाओं को जोड़ेगी। सः उक्तवान् यत् भारतं ज्ञानस्य, कौशलस्य च देशः अस्ति, तथा च बौद्धिकशक्तिः देशस्य महती शक्तिः अस्ति इति। तेनोक्तं यत् ITI इतीमानि न केवलम् औद्योगिकशिक्षायाः प्रमुखसंस्थाः अपितु आत्मनिर्भर भारतस्य कार्यशालाः अपि सन्ति इति। भारतरत्न कर्पूरी ठाकुरस्य योगदानस्य स्मरणं कुर्वन् प्रधानमन्त्री अवदत् यत् सः स्वस्य सम्पूर्णं जीवनं समाजसेवायां समर्पितवान्। श्रीमोदी अवदत् यत् तस्य नाम्नः स्थापितं कौशल विश्वविद्यालयं तस्य दूरदृष्टिं प्रवर्तयितुं प्रबलं साधनरूपेण कार्यं करिष्यति। आज बिहार के युवाओं के लिए भी इस मंच से अनेक योजनाओं और परियोजनाएं समर्पित हुई है। बिहार में नई स्किल ट्रेनिंग यूनिवर्सिटी, अन्य यूनिवर्सिटीज में सुविधाओं का विस्तार, नौजवानों के लिए युवा आयोग, हजारों युवाओं को पक्की सरकारी नौकरी का नियुक्ति पत्र, ये सब बिहार के युवाओं के बेहतर भविष्य की गारंटी है। देशे सम्प्रति GST बचत उत्सवः प्रचलति। बिहारस्य यूनां कृते द्विगुणित बोनस इत्यस्य समयः अस्ति इति अपि प्रधानमन्त्री उक्तवान्। प्रधानमन्त्रिणा बिहारस्य, देशस्य च युवानः GST इत्यस्य ह्रासाय अभिनन्दिताः। जब स्किल्स बढ़ती है, देश आत्मनिर्भर होता है, निर्यात बढ़ता है, तो रोजगार के अवसर भी बढ़ते हैं। 2014 से पहले भारत को फ्रेजाइल 5 इकोनॉमी कहा जाता था, यानी ग्रोथ कम थी, रोजगार भी बहुत कम थे। आज भारत टॉप 3 इकोनॉमी बनने की तरफ आगे बढ़ रहा है।
अवसरेऽस्मिन् श्रीमोदी 34 राज्येषु केन्द्रशासितप्रदेशेषु च 400 नवोदयविद्यालयेषु 200 एकलव्य आदर्श आवासीय विद्यालयेषु च स्थापितानां 200 यावत् व्यावसायिक कौशल प्रयोगशालानाम् उद्घाटनम् अकरोत्। प्रधानमन्त्रिणा बिहारस्य नवीकृतां मुख्यमन्त्री निश्चय स्वयं सहायता भत्ता योजनापि आरब्धा, यस्य अन्तर्गतं प्रतिवर्षं प्रायः 5 लक्षं स्नातकयुवानः निःशुल्क कौशल प्रशिक्षणेन सह 2 वर्षपर्यन्तं 1,000 रूप्यकाणि मासिक भत्ताः प्राप्नुयुः। प्रधानमन्त्रिणा नरेन्द्रमोदिना अपि अस्मिन् कार्यक्रमे कौशल विकास उद्यमशीलता मन्त्रालयस्यान्तर्गतम् औद्योगिक प्रशिक्षण संस्थानानां 46 अखिल भारतीय शीर्षस्थाने स्थितेभ्यः जनेभ्यः सम्मानं कृतम्। प्रधानमन्त्रिणा श्री नरेन्द्रमोदिना अद्य तेषां सर्वेषां जनानां प्रयत्नाः प्रशंसिताः, यैः स्वस्थ नारी सशक्त परिवाराभियानं भारतस्य नारीशक्तेः हिताय भवेदिति विचिन्त्य महान् परिश्रमः कृतः। केन्द्रीयमन्त्रिणा जगत्प्रकाश नड्डा इत्यनेन प्रकाशितस्य सामाजिक सञ्जालीय सन्देशस्य प्रत्युत्तररूपेण श्रीमोदिना प्रोक्तं यत् एतत् अभियानं जनसहभागितायाः उत्कृष्टम् उदाहरणम् अस्ति। प्रियाः श्रोतारः, संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः www.newsonair.gov.in वेबसाइट इत्यत्र अथ न्यूज़ ऑन एआईआर मोबाइल ऐप इत्यत्र अपि उपलब्धो भविष्यति। गृहमन्त्री अमितशाहः अग्रिमे वर्षे मार्च मासस्य 31 दिनाङ्कपर्यन्तं देशं वामपक्ष उग्रवादात् मुक्तं कर्तुं केन्द्रसर्वकारस्य सङ्कल्पं पुनरुच्चारितवान्। माओवादिनः हिंसायाः परित्यागं कृत्वा समाजस्य मुख्यधारायां सम्मिलिताः भवेयुः इति आह्वानं कुर्वन् श्रीशाहः अवदत् यत् ये सशस्त्रसङ्ग्रामस्य मार्गम् अनुवर्तन्ते ते सुरक्षासेनायाः कठोराचरणं सम्मुखीकरिष्यन्ति। अद्य छत्तीसगढ़स्य जगदलपुरे बस्तर दशहरा लोकोत्सवम् अभिसम्बोधयन् केन्द्रीय गृहमन्त्री अवदत् यत् नक्सल समस्यायाः कारणात् बस्तर प्रदेशः दीर्घकालात् विकासात् वञ्चितः अस्ति इति। मुख्यनिर्वाचनायुक्तस्य ज्ञानेश कुमारस्य नेतृत्वे निर्वाचनायोगेन अद्य आगामिने विधानसभा निर्वाचनार्थं सज्जताम् आलक्ष्य राजनैतिकदलैः सह विचारविनिमयः कृतः। अत्रावसरे भाजपा, जदयू, राजद, वामपन्थी दलैः सह इतरेषाम् 8 राजनैतिकदलानां प्रतिनिधयः स्वतन्त्र निष्पक्ष समावेशक शान्तिपूर्ण निर्वाचनार्थं स्वकीयान् परामर्शान् प्रस्तुतवन्तः। उपवेशनानन्तरं बिहारस्य भाजपा अध्यक्षः दिलीप जायसवालः निर्वाचनायोगं निवेदितवान् यत् निर्वाचनं तावद्द्वयोः चरणयोः भवेत्, सहैव एतत् आगामि मासस्य 3-4 दिनाङ्कात् परं सम्पद्येत। Paramilitary force ka presence of paramilitary force in the area ahead of the voting day will instill confidence among the voters. Also, voters should be alerted through SMS and webcast service about the polling day. We have also requested the election be held in 1 or 2 phases to ease the process. 2 फेज तक में करवा लिया जाए। केन्द्रीय स्वास्थ्य मन्त्रालयेन परामृष्टं यत् 2 वर्षात् अल्पवयस्केभ्यः बालेभ्यः कासशौत्ययोः समनौषधयः नैव प्रदद्युः। मन्त्रालयेन प्रोक्तं यत् सामान्यतः 5 वर्षात् अल्पवयस्केभ्यः बालेभ्यः एतासाम् औषधीनां प्रयोगः नानुशंस्यते। सहैव अधिकवयस्केभ्यः बालेभ्यः अपि एतासां प्रदानं सावधानतया चिकित्सकीय अवलोकने एव करणीयमिति। एतदर्थं मन्त्रालयेन सर्वेषु राज्येषु केन्द्रशासितप्रदेशेषु च स्वास्थ्य सेवा निदेशकेभ्यः पत्रं प्रेषितम्। जम्मूकश्मीरप्रदेशे प्रतिकूल ऋतोः कारणात् श्वः आरभ्य मासस्य 7 दिनाङ्कपर्यन्तं श्रीमाता वैष्णोदेव्याः यात्रा स्थगिता भविष्यति। तीर्थयात्रिणां सुरक्षायाः स्वास्थ्यस्य च दृष्ट्या अयं निर्णयः कृतः अस्ति। भक्ताः श्रीमाता वैष्णोदेवी श्राइन बोर्ड इत्यस्य सञ्जालीय माध्यमेन अन्यैः अधिकृत सम्प्रेषण माध्यमैः च अधिकृतानि अद्यतनीयानि विवरणानि अनुसरणं कर्तव्यम् इति सूचितम् अस्ति। भारत ऋतुविभागेन अद्य बिहार उपहिमालयीय पश्चिमबंग सिक्किमेषु च प्रचण्डवृष्टेः पूर्वानुमानं रक्तवर्णीय सञ्चेतनापि प्रसारिता अस्ति। पूर्वीय उत्तरप्रदेशे प्रचण्डवृष्टेः नारङ्गवर्णीय सञ्चेतनापि प्रदत्तास्ति। क्रिकेट क्रीडायाम् अद्य अहमदाबाद नगरस्य नरेन्द्र मोदी क्रीडाङ्गणे प्रथमायां निकष क्रीडायां भारतीय दलेन वेस्ट इण्डीज दलं 40 अधिकैक 100 धावनाङ्कैः पराजितम् इति वार्ताः।